ॐ ईर्ष्यायाध्रायम् प्रथमाम् प्राथमस्या उतापराम् अग्निम् हृदय्या अंशोकन्तन्ते निर्वापयामसि यथा भूमिर्मृतमानामृतान्मृतमानस्तरा यथोतमम् वृषो मना एवैर्ष्योर्मृतम् मनाः अदो यत्ते हृदश्रुतम् मानस्तम् पातयिष्णुकम् ततस्त ईर्ष्यामुञ्चामि निरोष्माणम् धृतेरिव पुनन्तु मा देवजनाः पुनन्तु मनावोधिया पुनन्तु विश्वा भूतानि पवामानः पुनातु मा पवामानः पुनातु मा क्रत्वे दक्षाय जीवसे अथो अरिष्टतातये उभाभ्याम् देवसवितः पवित्रेण सवेन च अस्मान् पुनीहि चक्षासे।